तत्त्वे सदा लीनो रामकृष्ण समाज्ञया यो धर्मस्थापनरतो वीरेशं तं नमाम्यहम् वीरेशं तं नमाम्यहम्। मुनित्रयं नमस्कृत्य तदुक्ति परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। इतः पूर्वं योनिलुक् इति सूत्रं पठितम्। अजादौ प्राग्दिव्यतीये प्रत्यये विवक्षिते युवार्थे विद्यमानस्य प्रत्ययस्य लुक् भवति। लुचुकस्य गोत्रापत्यं ग्लुचुकायनिः इति तत्र गोत्रापत्ये रूपमुक्तम्। पुनः फक्फिञोरन्यतरस्यामिति अग्रिमसूत्रेण प्राचामवृद्धात् फिन् बहुलम् इति सूत्रेण तत्र फिन् प्रत्ययः उक्तः, तस्य लुक् भवति इति तत्र यून्यर्थे युवार्थे विद्यमानस्य अण् प्रत्ययस्य लुक् भवति इति। अतः ग्लौचुकायनः तस्य छात्रः अपि ग्लौचुकायनः अणः लुकि ऊर्ध्वत्वाभावात् छोन इति उक्तम्। इदानीं तत्र पैलादिभ्यश्च इति सूत्रम्। तत्र ग्लौचुकायनः इति अवगतम् इति अहं चिन्तयामि। अतः अग्रे गमिष्यामि। यदि सन्देहः स्यात् प्रष्टुं शक्यते, नो चेत् अग्रे गमिष्यामि। इदानीं पैलादिभ्यश्च इति सूत्रम्। पैलादिगणे ये शब्दाः सन्ति तेभ्यः अपि युवप्रत्ययस्य लुक् भवति। अतः यूनिलुक् इति सूत्रम् अत्र अनुवर्तते। एभ्यः इत्युक्ते पैलादिगणे पठितेभ्यः शब्देभ्यः इति। तत्र पैल, शालंकी, सात्यकी, सात्यंकामी, राहवी, रावणी, औदंची, औदव्रजी, औदमेघी, औदवज्री, औदमज्जी, औदभृज्जी, दैवस्थानी, पैंगलोदायनी, राहक्षति, भौलिंगी, राणी, औदिन्य, औदन्यी, औद्गाहम, औद्गाहमानी, औज्जिहानी, औदशुद्धि। पुनः एकं गणसू तद्दक्षाणः इति। अयम् आकृतिगणोऽयम् इति लिखितम् इति पैलादिः। एवं पैलादिगणे एते शब्दाः सन्ति। तेभ्यः युवप्रत्ययस्य लुक् भवति इति। पीलायाः अण् पीलायाव इति। पीलायाः युवापत्यं पैलः इति रूपम् अग्रे साध्यते। तत्र प्रक्रिया कथम् इत्युक्ते, इदानीं पैलादिगणे यः शब्दः अस्ति तत्र पीला इति शब्दः मूलशब्दः। अतः पीलायाः
गोत्रापत्यम् इत्यर्थे पीलायाव इति वार्तिकेन अण् प्रत्ययो भवति। अतः पैल इति शब्दः निष्पन्नः। पीलायाः गोत्रापत्यं पैलः। तस्मात् नाम पैलशब्दात् अणोद्व्यचः इति अग्रे सूत्रम् आगमिष्यति। अणोद्व्यचः अत्र पैल इति द्व्यच् स्वरद्वयमस्ति। एवमेव अयं पीलायाव इति वार्तिकेन अण्णन्तः शब्दः। अतः पैल इति अण्णन्तः वर्तते, द्व्यच् वर्तते। अतः तस्मात् अणोद्व्यचः इति सूत्रेण अपत्यार्थे फिन् प्रत्ययो भवति। नाम फिन् प्रत्ययः इदानीं युवापत्यम् इत्यर्थे। गोत्रापत्ये तावत् पीलायाव इति वार्तिकेन अण् प्रत्ययः कृतः, पैल इति शब्दः निष्पन्नः। तस्मात् फिञ् प्रत्ययः उक्तः अणोद्विचः इति सूत्रेण। अतः पैल पुनः अग्रे फिञ् नाम अणोद्विचः इति सूत्रेण। इदानीं फिञ् प्रत्ययः युवार्थे वर्तते। एवं पैल इति शब्दः इदानीं पैलादिगणे अस्ति। अतः पैल इत्यस्मात् विद्यमानस्य फिञ् प्रत्ययस्य अणोद्विचः इति सूत्रेण विहितस्य फिञ् प्रत्ययस्य लुक् भवति। अतः पैलः विभक्तिकार्ये पैलः इत्येव। नाम पीलायाः गोत्रापत्यं पैलः, पीलायाः युवापत्यमपि पैलः। अतः पैलः नाम पिता पुत्रश्च इति लिखितम्। पिता इत्युक्ते गोत्रापत्यं, पुत्रः इत्युक्ते युवापत्यम् इत्यर्थः। अतः पीलायाः गोत्रापत्यं पैलः, पीलायाः युवापत्यं पैलः इति तत्र फिन् प्रत्ययस्य लुकि एकमेव रूपं भवति। परन्तु अर्थः पैलः इत्युक्ते गोत्रापत्यमपि भवति, पैलः इत्युक्ते युवापत्यमपि भवति। अत एव तत्र पुत्रः पिता इति लिखितम्। इदानीं तत्र बालमनोरमायां पैलादिभ्यश्च निक्षत्रियार्ष योनिलुगणयोः इति सूत्रात् योनिलुक् इत्यनुवर्तते। पैलादिपुत्रे नक्षत्रियार्ष इत्यादि सूत्रात् योनिलुक् इत्यनुवर्तते। तदाह एभ्यः युवप्रत्ययस्य लुगिति। तत्र योनिलुक् इति सूत्रेण एव लुक् प्राप्यते खलु। अनेन सूत्रेण पुनः किमर्थं लुग् विधानम् इति चेत् तत्र योनिलुक् इति सूत्रेण अजादौ प्राग्दीव्यतीये विवक्षिते इति उक्तम्। अत्र अजादिप्रत्यये अविवक्षितेऽपि प्राप्त्यर्थमिदम्। अजादौ प्राग्दीव्यतीये विवक्षिते एव तत्र तत्र योनिलुक् इति सूत्रेण लुग् उक्तः। अत्र अजादिप्रत्ययः एव भवेदिति नास्ति नियमः। अत्र हलादिप्रत्ययः भवति चेदपि चिन्ता नास्ति इति। अतः अजादिप्रत्यये अविवक्षितेऽपि अत्र लुग् प्राप्त्यर्थम् इदं सूत्रम् इति। पीलाया इति पीलायाः गोत्रापत्यमित्यर्थे स्त्रीभ्यो ढक् इति ढकं बाधित्वा पीलाया वा इत्यणु। पीला इति स्त्रीवाचकशब्दः। न पीलायाः गोत्रापत्यम् इति तत्र स्त्रीभ्यो ढक् इति सामान्यरूपेण अपत्यार्थे ढक् प्रत्ययः वक्ष्यते। अतः ढक् प्रत्ययं बाधित्वा पुनः अनेन सूत्रेण अनेन वार्तिकेन पीलाया वा इति वार्तिकेन अण् प्रत्ययः एव भवतु इति हेतोः पीलाया वा इति वार्तिकेन अण् प्रत्ययः उक्तः। अतः पीलायाः गोत्रापत्यम् इत्यर्थे स्त्रीभ्यो ढक् इति ढक् न भवति। ढकं बाधित्वा विशिष्य उक्तत्वात् पीलाया वा इति वार्तिकेन अण् प्रत्ययो भवति, पैलः इति सिद्ध्यति गोत्रापत्यम् इत्यर्थे। तस्मात् तस्मात् नाम पैल इत्यस्मात् गोत्रापत्यात् पैलस्य अपत्यं युवा नाम पीलायाः युवापत्यम् इत्यर्थः। पैलस्य अपत्यं युवा भवति।
यतोहि पीलायाः युवापत्यं चतुर्थापत्यम्, अतः पैलस्य अपत्यं युवा इत्यर्थे पैलादिभ्यश्च इति लुक् अणोद्यचः इति फिन् इत्यर्थः। पैलादिभ्यश्च इति सूत्रेण लुक् भवति। कस्य? अणोद्यचः इति सूत्रेण यः युवापत्यार्थे फिन् प्रत्ययः उक्तः, तस्य फिन् प्रत्ययस्य अनेन सूत्रेण पैलादिभ्यश्च इति सूत्रेण लुक् भवति। अतः तात्पर्यं किं सिद्धं? पैलः इत्युक्ते पीलायाः गोत्रापत्यस्य अपत्यम्, पीलायाः गोत्रापत्यस्य अपत्यं नाम युवापत्यम् इत्यर्थः। तत्र पीलायाः युवापत्यमिति पर्यवस्यति। पीलायाः गोत्रापत्यस्य अपत्यम् इत्युक्ते कः भवति? पीलायाः युवापत्यं भवति, तावदेव। नाम पीलायाः पुत्रः, पीलायाः पौत्रः, पीलायाः प्रपौत्रः इति तात्पर्यम्। अतः पीलायाः पत्यं पैलः, पीलायाः युवापत्यमपि पैलः इति तात्पर्यम्। तस्य तस्य लुक्, कस्य लुक्? अणोद्विचः इति सूत्रेण विहितस्य किञ् प्रत्ययस्य लुक् इति। तस्य नाम युवार्थक फिञ् प्रत्ययस्य अनेन लुग्, अनेन इत्युक्ते पैलादिभ्यश्च इति सूत्रेण लुग् भवति। पैलादिगणपठितेभ्यः शब्देभ्यः युवप्रत्ययस्य लुग् भवति इति। पीलायाः गोत्रापत्ये युवापत्ये च पैलशब्द इत्याह। पीलायाः गोत्रापत्यं, पीलायाः युवापत्यं, तदेव पैलः, पैलशब्दः इत्याह। पैलः पिता पुत्रश्च, पिता इत्युक्ते गोत्रापत्यं, पुत्रः इत्युक्ते युवापत्यम् इति तात्पर्यम्। तदेव उच्यते यूनः पिता पैलः, एवं युवा अपि पैलः। पिता पुत्रः इत्युक्ते यूनः पिता, पुनः स्वयं युवा। एवञ्च तत्र पैलः पिता पुत्रश्च इति लिखितम्। अत्र कोऽपि सन्देहः अस्ति वा पैलादिभ्यश्च इति सूत्रविषये? तत्त्वबोधिनीमपि वदामि, ततः कोऽपि प्रश्नः स्यात्। पैलादिभ्यश्च निक्षत्रियार्षयुतो योनिरुगणयोः इति सूत्रात् योनि लुक् इति वर्तते इति तदाह युवप्रत्ययस्य लुक् इति। पीलायाः वा इत्यादि अपत्ये अणिविहिते गोत्रापत्येऽपि अणेव एको गोत्रे इति वक्ष्यमाणत्वात्। इदानीम् अपत्ये अणिविहिते, अपत्यार्थे अणिविहिते गोत्रापत्येऽपि अणेव, नाम पीलायाः अपत्यम् इत्यर्थेऽपि अणेव, पीलायाः गोत्रापत्यम् इत्यर्थेऽपि अणेव। परन्तु तत्र युवापत्यार्थे एव केवलं कश्चित् प्रत्ययो भवति, नाम चतुर्थे अपत्ये। अन्यत्र तावत् एकः एव प्रत्ययः, नो चेत् तदारभ्य इदानीं बहवः गताः, तर्हि तेषु सर्वेष्वपि एकैकः प्रत्ययः भवति चेत् एकस्मात् शब्दात् सहस्रं प्रत्ययः भवेयुः। तत्र पीलायाः अपत्यं पैलः, पीलायाः गोत्रापत्यं पैलः, पीलायाः युवापत्यं पैलः, पुनः पीलायाः तद्गोत्रापत्यम्, एवमेव अग्रे अग्रे वंशावल्यां यदि गच्छामः तर्हि अण्प्रत्ययपरम्परा स्यात्। अतः किमुक्तम्, अग्रे एको गोत्रे इति तत्र नियमसूत्रमस्ति, गोत्रे एकः एव अपत्यप्रत्ययो भवति, अन्ये प्रत्ययाः न भवन्ति इति। अतः तत्र प्रत्ययपरम्परा न भवति एको गोत्र इति वक्ष्यमाणत्वात् इति तात्पर्यम्। ततः अनन्तात् पैलशब्दात्, नाम पीलायाः गोत्रापत्यमित्यर्थे पीलाया वा इति वार्तिकेन यः अण्प्रत्ययः उक्तः, तादृशात् अनन्तात् पैलशब्दात् अपत्येऽपि विधीयमानः फिञ् युवापत्ये पर्यवस्यति। नाम पैलशब्दात् अपत्ये अर्थे विधीयमानः यः फिञ् अस्ति, सः पीलायाः युवापत्यमित्यर्थे
विहितः वर्तते इति पर्यवस्यति। तस्य च फिञः अनेलौ इत्यर्थः। तस्य युवापत्यार्थे विद्यमानस्य फिञ् प्रत्ययस्य अणोद्यजः इति सूत्रेण विहितस्य अनेन सूत्रेण नाम पैलादिभ्यश्च इति सूत्रेण लुग् भवति। अतः एवञ्च पीलायाः अपत्ये, पीलायाः गोत्रापत्ये, पीलायाः युवापत्ये च अवैरूप्येण पैलशब्दः प्रयुज्यते। नाम वैरूप्येण न, समानरूपेण पैलशब्दः प्रयुज्यते इत्याह। नाम पीलायाः अपत्यमित्यर्थेऽपि पैलः, पीलायाः गोत्रापत्यमित्यर्थेऽपि पैलः, पीलायाः युवापत्यमित्यर्थेऽपि पैलः इति। अतः पैलः पिता पुत्रश्च इति। तत्र पैलः पिता पुत्रश्च इत्युक्ते गोत्रापत्यं युवापत्यम् इति तदेव उच्यते। पैलादिषु ये इञ्जन्ताः शालङ्की, सात्यकी, औदमेयी, पैङ्गली प्रभृतयः तेभ्यः इनः प्राचामिति लुकि सिद्धे अप्राचाम अप्राचामर्थः पाठः इति ज्ञेयम्। इदानीं तत्र इनः प्राचामिति अग्रिमं सूत्रमस्ति। इनः प्राचामिति सूत्रेण इञ्जन्तात् शब्दात् युवप्रत्ययस्य लुकि प्राप्ते। पुनः अत्र गणे एते शब्दाः किमर्थाः? नाम शालङ्की, सात्यकी इत्यादि इञन्ताः शब्दाः किमर्थाः? तत्र इनः प्राचाम् इति सूत्रेणैव तत्र लुग् विधीयते खलु। तर्हि अत्र पैलादिभ्यश्च इति सूत्रे पुनः तेषां पाठः किमर्थः? यतोहि इञन्तत्वात् तात्यकी इत्यादि शब्देभ्यः तत्र युवप्रत्ययस्य लुक् भवत्येव। अतः पुनः पैलादिगणे किमर्थं पाठः इति चेत् उच्यते पैलादिषु ये इञन्ताः शालङ्की इत्यादयः तेभ्यः इनः प्राचामिति लुकि सिद्धे, इनः प्राचामि सूत्रेण इव लुकि सिद्धे अत्र किमर्थं पैलादिगणे एतेषां पाठः किमर्थः इति चेत् अप्राचामर्थः। नाम तत्र इनः प्राचां खलु, अत्र प्राग्भिन्नेपि अर्थे ये यः युवप्रत्ययः अस्ति तस्य लुक् भवेत् इत्यर्थः। अतः एभ्यः युवप्रत्ययस्य लुक् नाम एभ्यः इत्युक्ते पैलादिगणपठितेभ्यः शब्देभ्यः तत्र युवप्रत्ययस्य लुक् भवति। युवप्रत्ययार्थे विद्यमानस्य युवार्थे विद्यमानप्रत्ययः लुक् भवति इति। तत्र ये प्राग्देशवाचकाः न सन्ति अप्रामिति उक्तम्, अप्राञ्चो वर्तन्ते तेभ्यः अपि तेषामपि तत्र लुक् स्यात्। तन्निमित्तं पैलादिगणे तत्र सात्यङ्की, शालङ्की, सात्यकी, औदमी इत्यादि शब्दानां पाठः कृतो वर्तते। नो चेत् इञन्तत्वात् इनः प्राचाम्य सूत्रेणैव तत्र लुग् भवितुम् अर्हति। परन्तु तत्र प्राचामिति उक्तम्। अत्र तु सामान्यरूपेण सर्वेषां प्राचां तावत् इनः प्राचामित्यनेन, अन्येषां तावत् पैलादिभ्यश्च इति सूत्रेण तत्रापि गणे ये सन्ति तेषामेव, तत्र सर्वेषां न। पुनः शालङ्की, सात्यकी इति इत्यादि शब्दाः ये गणे सन्ति तेषामेव इञ्जन्तानां तत्र पूर्वसूत्रेण लुक्। तदपि अप्राचां तद् मुख्यमस्ति। अप्राचां प्राग्भिन्नदेशीयानाम् इत्यर्थः। अवगतम्? कोऽपि सन्देहः अस्ति वा? महोदय, हम्म तत्र बालमनोरमायां हम्म यूनः पिता युवा चेत्यर्थः इति वाक्यस्य विवरणं कथं हाँ, पुनः इदानीं किञ्चित् यूनः पिता, युवापत्यं कः? पीलायाः युवापत्यं नाम चतुर्थापत्यं। अस्तु। युवापत्यं फोर्थ जनरेशन। तर्हि आम्। पीलायाः युवापत्यम् इत्युक्ते चतुर्थापत्यमस्ति। तस्य पिता कः इत्युक्ते गोत्रापत्यम्। उत्तरपत्यं। यथा यतोहि पीलायाः गोत्रापत्यस्यैव अपत्यं खलु युवापत्यम्।
पीला इति मूलव्यक्तिः। पीलायाः अपत्यमपि पैलः इति भवति। आम् पीलायाः गोत्रापत्यं नाम थर्ड जनरेशन। पीलायाः युवापत्यम् इत्युक्ते फोर्थ जनरेशन। अच्छा तत्र थर्ड एंड फोर्थ तृतीयं पुनः चतुर्थं यदपत्यमस्ति तत्र समानं रूपम् इत्यर्थः। अस्तु अतः यूनः पिता इत्युक्ते गोत्रापत्यं। सः कः? सः पैलः। स्वयं युवा यः अस्ति, युवा इत्युक्ते चतुर्थापत्यं, पीलायाः युवापत्यं, सः कः? सः अपि पैलः एव। कथं पैलः सः इत्युक्ते अनेन सूत्रेण लुक्, पैलादिभ्यश्च इति सूत्रेण युवप्रत्ययस्य अणोद्यचः इति सूत्रेण विहितस्य फिञ् प्रत्ययस्य लुक् खलु। लुक् भवति चेत् तस्य अर्थस्तु भवति, परन्तु प्रत्ययः लुप्यते। अस्तु हम्म। आम् यः लुप्यते, यः शिष्यते सः लुप्यमानार्थाभिधायी इति अस्ति नियमः। सः प्रत्ययः लुप्यते चेदपि तदर्थः न लुप्यते, तदर्थः भासते इति। तथैव अतः यः शिष्यते सः लुप्यमानार्थाभिधायी इति। यः शब्दः अत्र पैलः इति शिष्टः सः लुप्यमानं युवापत्यरूपार्थमपि बोधयति। अस्तु अतः पीलायाः गोत्रापत्यमपि पैलः, पीलायाः युवापत्यमपि पैलः इति। यतोहि लुक् उक्तः, फिञ् प्रत्ययस्य लुक् उक्तः। यदि तत्र अणोद्विचः इति फिञ् स्यात्, फिञ् भवति चेत् यथा तत्र ग्लौचुकायनिः इति जातमासीत्, तत्र अत्रापि पैलायनिः इति अनिष्टं स्यात्। अतः तत्र फिञ् प्रत्ययस्य लुग् उक्तः पैलादिभ्यश्च इति सूत्रेण। सम्यक् ज्ञातं। धन्यवादः महोदय। अन्येषां? महोदय अत्र तत्त्वबोधिन्यां प्राचाम् इति पदस्य स्पष्टतया न अवगतम्। प्राचाम् इत्युक्ते इञः प्राचाम् इति अग्रे सूत्रमस्ति खलु। प्राचाम् नाम तत्र इदानीं प्राचाम् उदीचाम् एवं रूपेण कदाचित् तत्र ऋषिग्रहणे नाम विकल्पार्थे ग्रहणं क्रियते, परन्तु तत्र इञः प्राचाम् इत्यत्र प्राचाम् नाम प्राग्देशीयानाम् इत्यर्थः। पूर्वस्यां दिशि ये भवन्ति ते प्राञ्चः, तेषाम् इति अर्थः। तत्र इञः प्राचाम् इति सूत्रेण प्राग्देशे ये सन्ति तेषामेव तत्र लुक्, तेभ्यः एव योः प्रत्ययस्य लुक् इत्यर्थः। परन्तु अत्र अप्राचां नाम ये प्राग्देशे न सन्ति तादृशानामपि लुक् स्यात्। तन्निमित्तम् अत्र पैलादिगणे एतेषां पाठः इञ्जन्तानां। नो चेत् इञः प्राचामि सूत्रेण शालङ्की सात्यकी औदमेयी एतेषां इञः प्राचामि सूत्रेणैव तत्र युवप्रत्ययस्य लुक् भवितुमर्हति। पुनः पैलादिगणे एतेषां पाठः किमर्थः इति प्रश्नः। परन्तु इञः प्राचाम् इत्यत्र प्राचाम् इति उक्तम्। अत्र तावत् केऽपि भवितुम् अर्हन्ति, केवलं प्राञ्चः एव भवेयुः इति नास्ति, अन्येषामपि। अतः अप्राचाम् अर्थः इति लिखितम्। प्राचां तावत् इञः प्राचाम् इति लुक्, अप्राचां तावत् पैलादिभ्यश्च इति सूत्रेण लुक्। ओके, तर्हि लुक् नित्यं भवेत् इति वा? नित्यमेव। प्राचाम् इति ग्रहणेन विकल्पेन इति नास्ति। प्राचाम् अवरुद्धात् फिन् बहुलम् इत्यादिषु यथा तत्र प्राचाम् इति विकल्पार्थकः अस्ति, तद्वत् अत्र प्राचाम् इति विकल्पार्थः नास्ति। तद् व्याख्यानमेव शरणम्। तत्र निर्णयः कथम् इत्युक्ते व्याख्यानमेव शरणम् इति लिखितम्। अवगतम्। ओके। अन्यः कोऽपि सन्देहः पैलादिभ्यश्च सूत्रविषये? ओके, अस्तु तर्हि इदानीम् अग्रे तर्हि एकम् उदाहरणं तत्र दत्तं। पीलायाः गोत्रापत्यं पैलः इति, तत्र पीलाया वा इति वार्तिकेन अण्प्रत्यये भवति। पीलाया वा, पीलायाः गोत्रापत्यं पैलः।
पीलायाः युवापत्यम्, पीलायाः युवापत्यम्, युवापत्यम् इत्युक्ते चतुर्थापत्यम्। तस्मिन् अर्थे अणोद्विजः इति सूत्रेण पैलशब्दात् पिञ् प्रत्ययः प्राप्तः, पिञ् प्रत्ययः भवति। परन्तु तस्यैव पिञ् प्रत्ययस्य युवार्थकस्य अनेन सूत्रेण पैलादिभ्यश्च इति सूत्रेण लुक् भवति इति तात्पर्यम्। पुनः पैलादिभ्यश्च इति सूत्रेव एकं गणसूत्रमपि अस्ति। किं तत्? तद्राजाच्चाणः, तद्राजात् चाणः, तद्राजाच्चाणः इति गणसूत्रम्। तेन गणसूत्रेण तत्र तद्राजात्, तद्राजस्य बहुषु तेनैव स्त्रियाम् इति अग्रे वक्ष्यते। तद्राज इत्युक्ते तस्य देशस्य राजा। तस्मिन् अर्थेऽपि प्रत्ययाः भवन्ति। के प्रत्ययाः इत्युक्ते तत्र अग्रे द्व्यञ् मगध कलिंग सूरमसादण् इत्यादि सूत्राणि सन्ति। तेभ्यः तैः सूत्रैः तद्राजा इत्यर्थे एवं तदपत्यम् इत्यर्थेऽपि अण् प्रत्ययः भवति। यथा कलिंगः इति देशः, कलिंगः इति राजापि, मगधः इति देशः, मगधः इति राजापि। अतः यः राजापि वर्तते, यः देशः अपि वर्तते, तस्मात् तत्र एते प्रत्ययाः वक्ष्यन्ते अग्रे। इदानीं तद्राजाच्च अणः नाम तद्राजा इत्यर्थे यः अण् प्रत्ययः तदन्तात् तत्र लुक् भवति अनेन तत्र गणसूत्रेण युवप्रत्ययस्य लुकिति। अतः एतदपि गणसूत्रं लुकं विधत्ते। नाम एभ्यः, एभ्यः इत्युक्ते अत्र अस्मात् तद्राजात् अण्णन्तात् युवप्रत्ययस्य लुक् भवति इत्यर्थः। इदानीं तद्राजाच्चाणः, तद्राजात् च अणः इति वार्तिकं गणसूत्रं। तद्राजात् इत्युक्ते तद्राजक संज्ञकात् परस्य युवप्रत्ययस्य लुक्। नाम तद्राजा इत्यर्थे यः अण् प्रत्ययः, तस्मात् अण् प्रत्ययान्तात् शब्दात् युवप्रत्ययार्थे यः प्रत्ययः अस्ति तस्य लुक् भवति। उदाहरणार्थं वदामि, आङ्गः इति शब्दः अस्ति। आङ्गः, आङ्गः पिता, आङ्गः पुत्रश्च, यथा पूर्वमुक्तं तथैव। नाम अङ्गस्य राजा, अङ्गस्य, अङ्ग इति देशवाचकः, अङ्गस्य राजा आङ्गः। तत्र आङ्गः इति कथं सिद्धं? तद्राजा, अङ्गस्य राजा, तद्राजा तस्य राजा इत्यर्थे द्व्यञ् मगध कलिंग सूरमसादण् इति अत्र द्व्यञ्, द्व्यञ् नाम द्व्यच्, द्वि अच्। अत्र अङ्ग इति कति अज्वर्णाः सन्ति? अज्वर्णद्वयम्। अतः तद्राजात् इत्युक्ते द्व्यञन्तात्, द्व्यञन्तात् अग्रे अण् भवति। तद्राजा इत्यर्थे अण् प्रत्यये किं रूपम्? आङ्गः इति रूपं। नाम अङ्गदेशस्य राजा आङ्गः। इदानीम् आङ्ग इति अत्र अज् द्वयमस्ति। अतः तद्राज नाम अण्णन्तात् आङ्गशब्दात् फिञः लुक् इति तत्र व्याख्याने बालमनोरमायां पश्यन्तु, स्पष्टतया ज्ञायते। अङ्गशब्दः देशविशेषे, अङ्गकलिङ्ग इत्यादि शब्दाः सन्ति देशवाचकाः। अतः अङ्गशब्दः देशविशेषे वर्तते। तस्य राजा अङ्गः, तस्य राजा अङ्गः नाम द्व्यञ्मगध कलिंग सूरमसादण् इति अण् प्रत्ययः, तस्य राजा अङ्गः। आङ्गस्य गोत्रापत्यमपि आङ्गः, तस्य गोत्रापत्यं नाम आङ्गस्य गोत्रा, आङ्गस्य राज्ञः गोत्रापत्यमपि
आङ्गः एव। तत्र द्विन्मगध कलिङ्ग सूरमसादण् इति अण् प्रत्ययः। तस्यापत्यं युवा नाम आङ्गस्य अपत्यं युवा अपि आङ्गः एव। किमर्थम् इति चेत् अणोद्विचः इति भिन् अण्णन्तात् नाम आङ्गशब्दात् अण्णन्तात् अणोद्विचः इति सूत्रेण तत्र भिन् प्रत्ययः भवति प्राप्यते। तस्य अनेन सूत्रेण अनेन पयादिभ्यश्च इति सूत्रेण लुग् भवति। अतः अङ्गः इत्येव। नाम अङ्गस्य राजा अङ्गः, आङ्गस्य गोत्रापत्यमपि अङ्गः एव। आङ्गस्य गोत्रापत्यमपि अङ्गः एव। पुनः आङ्गस्य युवापत्यं नाम आङ्गस्य युवापत्यमिति चतुर्थापत्यमित्यर्थे तत्रापि अण् प्रत्ययः। अतः आङ्गस्य अपत्यं युवा अपि आङ्गः एव। अणोद्विचः इति भिन्न तस्यानेन लुक् इति तत्र बालमनोरमायाम् अस्ति। एवमेव तत्त्वबोधिन्यां तद्राजाच्चाणः गणसूत्रमिदं पैलादिभ्यश्च इति गणे एव एतत् सूत्रं पठितमिति कारणेन अस्य नाम अपि इदानीं पैलादिगणे तत्र तद्राजाच्चाणः इति गणसूत्रमस्ति इति कारणेन तद्राजवाचकात् अण्डन्तात् युवापत्यमित्यर्थे यः भिन् प्रत्ययः उक्तः अणोद्विचः इति सूत्रेण तस्य लुग् इत्यर्थः। अतः युवप्रत्ययस्य लुग् पैलादिभ्यश्च इति सूत्रेण विधीयते। तावत् तात्पर्यम्। अत एव तत्र तद्राजाच्चाणः गणसूत्रमिदं तद्राजसंज्ञकात् परस्य युवप्रत्ययस्य लुग् इत्यर्थः। तद्राजसंज्ञकात् प्रत्ययस्य तद्राजसंज्ञकात् परस्य युवप्रत्ययस्य युवप्रत्ययस्य नाम किञ् प्रत्ययस्य लुग् भवति इत्यर्थः। एवञ्च पैलादिभ्यश्च इति सूत्रविचारः सम्पन्नः। तत्र इनः प्राचामिति केषाञ्चन शब्दानां विषये प्राप्तं। तत्तु प्राग्देशीय वाचकानामेव शब्दानामस्ति। अत्र अप्राग्देशवाचकानामपि तत्र प्रवृत्तिर्भवेत् नाम युवप्रत्ययस्य लुग् भवेत् इति हेतोः पैलादिभ्यश्च इति विशिष्टं सूत्रम् उक्तम् इति तात्पर्यम्। महोदय अत्र अणोद्यचः इत्यनेन लुक् एव वा सिंहः? अणोद्यचः इति सूत्रेण भिन् लुक् तु पैलादिभ्यश्च इति सूत्रेण। तत्र भिन् प्रत्ययः युवापत्यार्थे भवति। तस्य प्रत्ययस्य लुक् अनेन सूत्रेण विधीयते पैलादिभ्यश्च इति सूत्रेण। पीलायाः युवापत्यं पैलः, पीलायाः गोत्रापत्यं पैलः। तर्हि भिन्नप्रत्ययः अस्ति खलु, भिन् प्रत्ययः अस्ति खलु इति चेत् भिन् प्रत्ययस्यैव लुग् विधीयते अनेन सूत्रेण। ओके। अङ्गस्य युवापत्यं न भवति वा? केवलम् आङ्गस्य एव युवापत्यं भवति। अङ्गस्य युवापत्यं न भवति वा? अच्छा, तस्य राजा अङ्गस्य खलु, राजा। राजा हा, हा। अङ्गदेशस्य राजा सः अङ्गः। अङ्ग हा, इति हा। देश, अङ्ग इति तत्र नाम न। अङ्गशब्दः देशविशेषे इति लिखितं खलु बालमनोरमायाम्। अङ्गशब्दः देशविशेषे तस्य राजा तद्राजा इति अत्र विवक्षितम् अङ्गः। अत एव अङ्गस्य गोत्रापत्यमपि अङ्गः इति लिखितम्। गोत्रापत्यमित्यर्थेऽपि अङ्गः एव भवति। द्वन्मगध इति तत्र अण्
पुनः तत्र अपत्यार्थेपि अण्भवति जन्मगत इति सूत्रेण राजार्थेपि अण्भवति अपत्यार्थेपि अण्भवति तद्राजस्य बहुषु तेनैव स्त्रियाम् इति तत्र तत्र कानिचन सूत्राणि सन्ति तैः उभयार्थेपि ते शब्दाः उभयार्थकाः नाम देशवाचकाः अपि सन्ति राजवाचकाः अपि सन्ति अत्र प्रकृते तत्र देशवाचकः स्वीकृतः अतः अङ्गदेशस्य राजा आङ्गः आङ्गस्य गोत्रापत्यमपि आङ्गः आङ्गस्य युवापत्यमपि आङ्गः यतोहि तत्र अण्प्रत्ययान्तात् अणोद्विचः इति भिन्यः प्राप्यते तस्य लुगनेन विधीयते पैलादिभ्यश्च इति सूत्रेण अतः लुक् भवति चेत् पुनः तदेव रूपं मूलरूपमेव अतः आङ्गः अङ्गस्य राजा आङ्गः अङ्गस्य गोत्रापत्यम् आङ्गः नाम आङ्गस्य आङ्गस्य गोत्रापत्यमपि आङ्गः आङ्गस्य युवापत्यमपि आङ्गः अतः आङ्गः इति त्रिषु स्थानेषु दृश्यते अवगतम् आम् महोदय वदतु। इदानीम् अग्रिमं सूत्रमस्ति इञः प्राचाम् इञः प्राचाम् इञः इति पञ्चमी प्राचामिति देशवाचकः प्राग्देशीयानां पूर्वदिग्भागे निवसताम् पूर्वदेशीयानाम् इति तात्पर्यम् अङ्गशब्दः देशविशेषे अङ्गशब्दः देशवाचकः अतः अङ्गः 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 इति भवति इदानीम् इञः प्राचाम् इति अग्रिमं सूत्रम् इञः प्राचाम् गोप्यः इञ तदन्तात् युवप्रत्ययस्य लुक् स्यात् तच्चेत् गोत्रं प्राचां भवति इति सूत्रार्थः अत्र इञः प्राचामिति इञः इति पञ्चमी प्राचामिति षष्ठी प्राचां नाम प्राग्भवानाम् इत्यर्थः अत्रापि नक्षत्रियार्षनितो योनि लुगणिनोः इति सूत्रात् योनिलुग् इति अनुवर्तते अतः इञ् प्रत्ययः अस्ति अतः तदन्तग्रहणम् इञ्यन्तात् इञ्यन्तात् शब्दात् परस्य युवार्थे विद्यमानस्य प्रत्ययस्य लुग् भवति इति अत्र अर्थात् इञः गोत्रार्थकत्वं लभ्यते अर्थात् नाम इन् प्रत्ययः कस्मात् भवति इत्युक्ते अपत्यार्थे कस्मात् शब्दात् भवति अतः इन् प्रत्ययस्य अर्थः अपत्यम् इति गोत्रार्थकत्वम् इति ज्ञायते यतोहि इञ्यन्तात् युवप्रत्ययः इति उच्यते तर्हि इन् प्रत्ययः गोत्रापत्यार्थे भवेत् तदा एव युवप्रत्ययस्य लुग् इति वक्तुं शक्यते अतः अर्थात् एतत् सिद्ध्यति तत्र सूत्रेण उक्तं परन्तु इन् प्रत्ययः गोत्रापत्ये भवति तस्मात् युवप्रत्ययस्य लुग् भवति इति सङ्गच्छते तदेव तत्र बालमनोरमायामस्ति इञः प्राचाम् इञ इति पञ्चमी प्रत्ययत्वात् तदन्तग्रहणम् इन् इति प्रत्ययः अतः प्रत्ययग्रहणे यस्मात् सः विहितस्तदादेस्तदन्तस्य ग्रहणम् इति परिभाषा अस्ति अतः प्रत्ययत्वात् तदन्तग्रहणं प्रत्ययविधौ तदन्तग्रहणं भवति अतः इन् इत्युक्ते इञ्जन्तात् इत्यर्थः नक्षत्रिय इति इत्यतः यूनिलुग् इत्यनुवर्तते युवप्रत्यार्थे युवार्थे विद्यमानस्य प्रत्ययस्य लुग् इति इञ् एवञ्च सूत्रार्थः इञ्जन्तात् परस्य युवप्रत्ययस्य लुग् इत्यर्थः इति तावत् अर्थात् इञः गोत्रार्थकत्वं लभ्यते इन् प्रत्ययस्य गोत्रार्थकत्वं कथं लभ्यते इत्युक्ते युवप्रत्ययस्य लुग् उक्तः तर्हि तस्मात् पूर्वं गोत्रप्रत्ययः एव भवेत् अतः अर्थात् इन् प्रत्ययस्य गोत्रार्थकत्वं ज्ञायते इति तात्पर्यम् तदेव लिखति गोत्रे यः इञ् तदन्ताद् युवप्रत्ययस्य लुग् इति
प्राचामिति गोत्रविशेषणम् प्राचामिति गोत्रविशेषणं न तु विकल्पार्थम् प्राचामिति अत्र गोत्रविशेषणं नाम प्राचां गोत्रमिति प्राग्देशे विद्यमानानां गोत्रवाचकानाम् इति प्राचां यद् गोत्रं नाम इदानीम् उत्तरभारते अथवा उत्तरदिशि केषाञ्चन गोत्रं भवति दक्षिणदिशि केषाञ्चन गोत्रं भवति पूर्वदिशि केषाञ्चन गोत्रं भवति प्रत्यग्दिशि पश्चिमदिशि केषाञ्चन गोत्रं भवति अतः अत्र प्राचामित्युक्ते विकल्पार्थः नास्ति प्राचाम् उदीचाम् इति अस्ति चेत् विकल्पार्थः इति उक्तमस्ति परन्तु अत्र प्राचामित्युक्ते प्राग्देशे पूर्वस्यां दिशि विद्यमानानाम् इत्यर्थः तदेव उच्यते अत्र प्राचामिति गोत्रविशेषणम् इति बालमरोण प्राचामिति गोत्रविशेषणं भवति अतः प्राचां गोत्रं चेत् इत्यर्थः न तु विकल्पार्थं विकल्पार्थे नास्ति कथं ज्ञायते व्याख्यानात् एवं रूपेण भाष्यादिषु व्याख्यानं कृतम् अतः तदेव व्याख्यानमादाय अत्रापि लिख्यते कौमुद्यां प्राचां गोत्रं चेत् इत्यर्थः प्राचां गोत्रं चेत् तत्र युवप्रत्ययस्य लुग् भवति इति तात्पर्यम् तदेव उच्यते तदाह तच्चेत् गोत्रं प्राचां भवति इति प्राचामित्युक्ते प्राग्देशीयमित्यर्थः प्राग्देशे विद्यमानं नाम प्राच्यां दिशि यद् गोत्रं भवति तद् गोत्रप्रत्ययान्तात् शब्दात् युवप्रत्ययस्य लुक् इत्यर्थः इञ्जन्तात् उदाहरणार्थं तत्र पान्नागारिः इति उदाहरणं पान्नागारिः पन्नागारस्य अपत्यं पन्नागारस्य अपत्यं नाम प्राग्देशे पन्नागारः नाम कश्चित् प्राग्देशे नाम पूर्वस्यां दिशि पन्नागारः नाम कश्चित् वर्तते तस्य गोत्रापत्यम् इत्यर्थे नाम पन्नागारस्य गोत्रापत्यमित्यर्थे अत इञ् सूत्रेण इञ् प्रत्ययः भवति चेत् पान्नागारिः इति सिद्धम् पन्नागारस्य गोत्रापत्यं पान्नागारिः पान्नागारेः अपत्यं युवा पान्नागारेः अपत्यं युवा पान्नागारेः अपत्यं युवा इत्यर्थे पान्नागारि शब्दात् यनिञोश्च इति नाम इञ्जन्तः अस्ति खलु इदानीं पान्नागारि इति इञ्जन्तः अतः यनिञोश्च इति सूत्रेण फक् भवति युवापत्यार्थे फक् फक् भवति चेत् तस्य अनेन सूत्रेण लुक् यतोहि तत्र पान्नागारि इति यः शब्दः अस्ति तत्र पन्नागारः प्राग्देशे भवः अतः तद् गोत्रं प्राचां वर्तते प्राग्देशीयं वर्तते अतः पान्नागारि शब्दात् यः यनिञोश्च सूत्रेण युवप्रत्ययः यनिञोश्च सूत्रेण फक् प्रत्ययः उक्तः तस्य इञः प्राचामि सूत्रेण लुक् यतोहि प्रान्नागारि इति इञ्जन्तः शब्दः गोत्रार्थे विद्यमानः इञ्जन्तः शब्दः तस्मात् अपत्यं नाम युवापत्यम् इत्यर्थे यः यनिञोश्च सूत्रेण फक् भवति सः अनेन तत्र निषिद् नाम तस्य लुग् विधीयते अतः पान्नागारि फक् यनिञोश्च इति फक् तस्य लुग् अतः पन्नागारस्य युवापत्यं पान्नागारिः पन्नागारस्य गोत्रापत्यमपि पान्नागारिः तदेव लिख्यते पन्नागारस्य अपत्यम् अत इञ् इति इञ् पान्नागारिः यनिञोश्च इति फक् पान्नागारिः अतः पान्नागारिः इत्युक्ते पितापि भवति नाम गोत्रापत्यमपि भवति पान्नागारिः इत्युक्ते पुत्रः अपि भवति नाम युवापत्यमपि भवति इति तात्पर्यम् इदानीं तत्र
बालमनोरमायां प्राग्देशे पन्नागारो नाम कश्चित् तस्य गोत्रापत्यमित्यर्थे अत इनिति इनि पान्नागारिः इति रूपम् पान्नागारेः अपत्यं युवा इत्यर्थे पान्नागारि शब्दात् यनिनोश्च इति फक् तस्य फक् प्रत्ययस्य अनेन इत्युक्ते इनः प्राचाम् इति सूत्रेण लुक् एवञ्च किं सिद्धम् इति चेत् पन्नागारस्य गोत्रापत्ये युवापत्ये च पान्नागारिः इत्येव रूपमित्यर्थः इदं स्पष्टं लिखितम् पन्नागारस्य गोत्रापत्यं पान्नागारिः पन्नागारस्य युवापत्यमपि पान्नागारिः यतोहि फक् प्रत्ययस्य अनेन सूत्रेण लुगुच्यते इति तात्पर्यम् प्राचां किमिति गोत्रविशेषणं किमर्थमिति भावः प्राचां किम् इत्युक्ते प्राचाम् इत्यस्य गोत्रविशेषणत्वं किमर्थम् इति तात्पर्यम् तस्य उदाहरणम् उच्यते दाक्षिः दक्षस्य गोत्रापत्यं दाक्षिः सः पिता भवति इदानीं दाक्षेः युवापत्यं नाम दक्षस्य युवापत्यम् इत्यर्थे दाक्षायणः इति भवति तत्र इन् प्रत्ययस्य नाम दाक्षायणः इति यः यनिञोश्च इति फक् प्रत्ययो भवति तस्य लुग् नास्ति इञन्तात् लुक् फक् प्रत्ययस्य लुग् नास्ति किमर्थम् इति चेत् अत्र दाक्षिः इति यः शब्दः नाम दक्षः सः प्राग्देशीयः नास्ति अतः तत्र प्राचाम् इति कथनेन प्राग् दिशि विद्यमानं गोत्रं तद् दाक्षी इति न भवति दक्षस्य गोत्रापत्यम् इति यद्यपि दाक्षी इति गोत्रापत्यमस्ति तथापि तत्र लुग् न भवति यतोहि प्राचाम् इति कथितं प्राचां गोत्रमिति प्राचां गोत्रं नास्ति अत्र दक्षस्य गोत्रापत्यं दाक्षी इति प्राचां गोत्रं नास्ति अतः अत्र फक् प्रत्ययस्य लुग् न भवति अतः दक्षस्य गोत्रापत्यं दाक्षिः दाक्षेः युवापत्यं नाम दाक्षेः अपत्यं दाक्षायणः इति तत्र भवति अत्र लुक् न भवति यतोहि दाक्षिशब्दः प्राग्देशभवः नास्ति इति तात्पर्यम् एवञ्च वाचामिति गोत्रविशेषणं किमर्थमित्यर्थः दाक्षिः पिता दाक्षायणः पुत्रः अत्र रूपभेदः अस्ति यतोहि लुक् नास्ति दक्षस्य गोत्रापत्यं दाक्षिः अत इन्यसूत्रेण इन् प्रत्ययः तस्यापत्यं युवा दाक्षायणः यनियोश्च इति फक् तस्य लुग् न भवति यनियोश्च इति सूत्रेण लुग् न भवति किमर्थं दाक्षिशब्दस्य प्राग्देशीय गोत्रप्रत्यान्तत्वाभावेन दाक्षी इति यः शब्दः इञ्जन्तः गोत्रप्रत्यान्तः सः यद्यपि गोत्रप्रत्यान्तः परन्तु प्राग्देशीयः नास्ति दाक्षी इति शब्दः अतः अत्र प्राचाम् इत्युक्ते प्राचां गोत्रम् इति कथनेन नाम गोत्र शब्दस्य विशेषणत्वेन प्राचाम् इति स्वीकृतमिति कारणेन तत्र प्राचां गोत्रमस्ति चेदेव युवप्रत्ययस्य लुक् भवति अन्यथा नास्ति इति कथनेन दाक्षायणः इत्यत्र फक् प्रत्ययस्य लुक् न भवति अपि तु दाक्षी दाक्षायण इति रूपं सिद्ध्यति अत एव यनिञोश्च इति फक् तस्य लुग् न भवति किमर्थं दाक्षिशब्दस्य प्राग्देशीयगोप्रत्यान्तत्वाभावेन न युवप्रत्ययस्य फकः प्राग्देशीयगोत्रार्थकादिनः परत्वं नाम यः युवप्रत्ययः अस्ति फक् प्रत्ययः सः कुतः विहितः गोत्र प्रत्यान्तात् विहितः नाम दाक्षिशब्दात् विहितः तर्हि तस्य तस्मात् नाम इञ् प्रत्ययात् इञ्यन्तात् यः फक् प्रत्ययः अस्ति सः गोत्रार्थे नाम प्राग्देशीयगोत्रान्तात् नास्ति प्राग्देशीयगोत्रवाचकात् शब्दात् इञ्यन्तात् परः फक् प्रत्ययः नास्ति यद्यपि इञ्यन्तात् परः अस्ति गोत्रार्थात् परः अपि अस्ति परन्तु प्राग्देशीयगोत्रान्तात् नास्ति गोत्रार्थकात् इन् प्रत्ययान्तात् नास्ति अतः फक् प्रत्ययस्य लुगनेन नास्ति इति तात्पर्यम् अवगम्यते कोऽपि क्लेशः अस्ति तत्र तदेव उच्यते तत्त्वबोधिन्यापि इह प्राचाङ्ग्रहणं गोत्रविशेषणं न तु प्राचामवृद्धात् किं बहुलम् इत्यादिवत् विकल्पार्थमित्यत्र
व्याख्यानमेव शरणम्। एवं कथं वक्तुं शक्यते इत्युक्ते व्याख्यानमेव शरणम्। दाक्षिः पिता पुत्रश्च दक्षस्य अपत्यं गोत्रापत्यं च पुमान् दाक्षिः। नाम दक्षस्य अपत्यमपि दाक्षिः, दक्षस्य गोत्रापत्यमपि दाक्षिः। तस्मात् युवापत्यमित्यर्थे दाक्षायणः इति भावः। अतः एवं चिन्तनीयं, गोत्रापत्यमिति यत्र उच्यते तत्र अनन्तरापत्यमित्यर्थेपि स एव प्रत्ययः। अतः गर्गस्य गोत्रापत्यं गार्ग्यः, गर्गस्य गोत्रापत्यमपि गार्ग्यः। एवं यत्र गोत्रापत्यमिति उच्यते तत्र सामान्यापत्यं नाम अनन्तरापत्यमित्यर्थेपि स एव प्रत्ययः इति ज्ञातव्यम्। अतः दक्षस्य गोत्रापत्यं दाक्षी इत्युक्ते दक्षस्य अपत्यमपि दाक्षिरेव। अतः अतैन्यसूत्रेण सामान्यम् अपत्यं नाम अनन्तरापत्यं भवतु गोत्रापत्यं भवतु सामान्य अपत्यमित्यर्थे तत्र प्रत्ययः उक्तः। परन्तु युवापत्यमिति विशेषः अस्ति। जीवति त्वंशे युवा इत्यादि तत्र निर्देशाः सन्ति। अतः सर्वत्र युवप्रत्ययः न भवति। अतः दक्षस्य अपत्यं, दक्षस्य गोत्रापत्यं, दक्षस्य युवापत्यम्, एवं त्रयः अर्थाः। दक्षस्य अपत्यं, दक्षस्य गोत्रापत्यम् इत्यर्थे दाक्षी इत्येव। इदानीं दाक्षिः इति यः गोत्रार्थे प्रत्यय शब्दः अस्ति, तस्मात् युवापत्यमित्यर्थे फक् प्रत्ययः भवति, तस्य लुग् नास्ति। किमर्थं लुग् नास्ति इत्युक्ते दाक्षिशब्दः प्राग्देशीयगोत्रवाचकः नास्ति, अतः लुग् नास्ति इति तात्पर्यं, दलप्रयोजनम् अभवत्। एवम् अस्य सूत्रस्य सारः अवगतम्। एतादृशशब्दाः अद्यत्वे तु विरलाः, परन्तु क्वचित् शास्त्रादिषु अवलोक्यन्ते। अतः एतानि कानिचन सूत्राणि बहु प्राचीनशब्दान् निरूपयन्ति। कोऽपि सन्देहः? अवगतम्। पैलादिभ्यश्च इनः प्राचाम्। पुनः तत्र तद्राजाच्चाणः इति गणसूत्रं। पैलादिभ्यश्च इति सूत्रेव एकं गणसूत्रमस्ति। गणे सूत्रं भवति गणसूत्रमिति। पैलादिगणः तस्मिन् गणे सूत्रं, तर्हि गणसूत्रमिति उच्यते। महोदय, अत्र दक्षशब्दात् पैलादिभ्यश्च इति सूत्रस्य अन्वयं न भवति वा? पैलादिगणे नास्ति। एवं पैलादिगणे अपि नास्ति, अनन्तरं प्राचामपि नास्ति इति कारणेन लुग् लुप्तिः नास्ति। भवति। सत्यं, लुग् नास्ति एव। अनन्तरम् ओके, तर्हि पुनः श्वः मिलामः। अद्य एतावदेव स्थगयामि। परित्रयं नमस्कृत्य विभक्तिः परिभावि च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। यथाग्निर्दाहिका शक्ति रामकृष्णे स्थिता हि या सर्वविद्यास्वरूपां शारदां प्रणमामि।